श्रीगुरुभ्यो नमः। हरिः ओम्। आगमार्थं तु देवानाङ्गमनार्थं प्रक्षतां गुरुघण्टार्वं नित्यं देवताः कुमारलाञ्छनम् एष रक्षोहर श्रीमान्द्रमादनादनः अनेन घण्टामभ्यर्थवादयेत्ता मनोहरं देहो देवालये प्रोक्तो जीवो देवस्वासवः यजेर्ज्ञानमाल्यं सुखं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्मारिकविद्या विदधते स्तम्भैश्चैवैश्वैः द्वारीश्चाम्ररत्नाय खचिते शोभामहे मण्डितैः तत्रान्यैरविचित्रशङ्करवरी प्रोद्भासते स्वस्तिः युक्ताचारविरम्भ्रमण्डलैरेश्चरोपानगैः नानारत्नविरम्भेश्चकलैरत्कन्दरोभावकं माणिक्योज्ज्वलदैपदैत्रदिवे लक्ष्मीनाथात्मं ध्यायेर्मण्डपमर्तनेषु कलैः एवमिदं साधकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीर्मः धात्रैर्मः विधात्रैर्मः दक्षिणद्वारे द्वारश्रीर्मः चन्दायर्मः प्रतन्दार्मः पश्चिमद्वारे द्वारश्रीर्मः ध्वजायर्मः विजयार्मः उत्तरद्वारे द्वारश्रीर्मः शङ्खनिधयैर्मः पुष्पनिधयैर्मः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्मा दिशेन गुरुपारम्पर्यक्रमेण स्वगुरुपादां पुजं यावत्तावत् प्रणौमि। आश्रमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मोदेता आधारशक्तिमरासनाय नमः। प्रत्युद्वयादृतालोका देवित्वमष्टुनाधृता पञ्चधारयवान् देवी पवित्रं गुरुरासनं कूर्मासनाय नमः। अपसर्पन्दे भूता जय भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शन्द्रवाद्रा तीक्ष्णदमष्ट्रमहागाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यमनज्ञां धातुवर्हसे अपक्रामन्तो भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे। ॐ क्षं लं लं ब्रह्मस्तनाय वटन्। ओं गुरुभ्यो नमः। गङ्गणपतये नमः। दुर्गायै नमः। क्षं क्षेत्रपालाय नमः। सं सरस्वती नमः। पं परमात्मने नमः। प्रणवस्य परब्रह्म ऋषिः दैवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ओं भूः ओं भुवः ओं सुवः ओं वः वञ्जनं तपः ओं सत्यम्। ओम आपो ज्योतिर्भवं ब्रह्मभूतस्वरों ओं नमो नारायणाय। गंगाद्या सर्वतीर्था सन्निहिता सन्तु श्रीगंगे श्रीभागीरथी तच्छंयोरावृणी भय गातुं निज्ञाय गातुं निज्ञप्रजयीमि स्वस्तिरस्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगारुभयशतं छन्दोस्तुतिपदे एषन्तुरुस्पदे। ओं शान्ति शान्ति शान्तिः। आत्मशरीरश्लोकरशात्मङ्गलिशेखरस्योगे विष्णुकण्ठे रुद्रभागाः मूले तत्र सिद्धो ब्रह्मा मध्ये मातगणस्ताः क्षोधागरागुरुवे सप्तद्वीपा पुनराः ऋग्वेदोऽथ यजुर्वेदसामवेदोऽख्यद्रोणः अन्वैष्टहिरासहिरा सर्वे करहंसुभाषिताः अत्र गायत्री सावित्री शान्तपुष्टिकरी तथा आयान्तोपदेहस्य दक्षकारकाः सर्वे सप्तास्तीर्थानिजलाः गङ्गे चैवने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्यो ध्यानावाहनादि षोडशोपचारपूजाः समर्पयामि। आत्मने नमः। अन्तरात्मे परमात्मने नमः। गन्धपुष्पाक्षररूपैवैवेद्यनमस्कारादि सर्वोपचारपूजाः समर्पयामि। ओं स्वदक्षिणदिग्भागे ओं चतुरस्रमतलं कृत्वा व्यापकमण्डलाः इति सम्पूज्य प्रक्षाल्यमाधारं शङ्खं निधाय ॐ ॐ ॐ इति प्रणवेन सर्वापूर्य शङ्खाय नमः। चक्रान्माक्षं नरहीभवाचम् अमृतीभव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवतः पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्याय विद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात्। पाञ्चजन्याय विद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात्। पाञ्चजन्याय विद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात्। शङ्करेत्थं करशोदकेन निक्षिप्य देवस्य मूर्ध्नस्त्रिः प्रोक्ष पूजोपकरणं प्रोक्ष आत्मानं प्रोक्ष शङ्खमध्यस्थितं दोजं भ्रामितं केशवोपरि अङ्गलग्नमनुष्याणां कुम्भात्यायतं दहेत्। ॐ अहोदीपदेविरूपस्तं कर्मसाक्षी विघ्नगत यावत् क्रमसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपाधारयन्त्राय नमः। समर्पयामि। अद्य पूर्वोच्चदेवं गुणविशेषविशिष्टायां शुभतिथौ करिष्यमाणकर्मणः निर्विघ्नैर्वरवाप्त्यर्थं श्रीमहागणपतिप्रसादत्यर्थं महागणपतिपूजां करिष्ये। ॐ गणानान्त्वा अस्ते दूर्वाक्षरान् गृहीत्वा गणानान्त्वा गणपतिं भावहे कविं कवीनामुपमश्वस्त्वं ज्येष्ठरां ब्रह्मणां ब्रह्मणस्पदा आनशृण्वन्नोतिभिसेदहादरम्। ॐ भूः गणपतिमावाहयामि। ॐ भुवः गणपतिमावाहयामि। ॐ सुवः गणपतिमावाहयामि। ॐ भूर्भुवस्वः गणपतिमावाहयामि। गणपतये नमः। ध्यायामि ध्यानं समर्पयामि। आवाहयामि आसनं समर्पयामि। पादारन्दयोः वाद्यं वाद्यं समर्पयामि। हस्तयोः अर्घ्यमर्घ्यं समर्पयामि। मुखे आचमनीयमाचमनीयं समर्पयामि। स्नानं समर्पयामि। वस्त्रं समर्पयामि। उपवीतं समर्पयामि। आभरणं समर्पयामि। गन्धपुष्पाक्षरान् समर्पयामि। नवपूजां करिष्ये।
ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनामपूजां समर्पयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमाग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि। साज्यं त्रिपत्संयुक्तं बन्धिराजोषं वजा दिवं विहानवेश त्रैलोक्यतमिरापः दीपं दर्शयामि। नैवेद्यार्थे विश्वामित्र ऋषिः गायत्रीच्छं सविता देवता तत्सवितुर्वरेण्यं भृगो देवस्नेमिः धियो यो नः प्रचोदयात् ठम् अमृती भव सत्यं तत्तेन परिषञ्जामि। महागणपतये नमः। नैवेद्यार्थेयं कदलीफलन्दमहानैवेद्यं निवेदयामि। तत्सतफलमस्तु अभ्योऽस्मै स्वाहा। ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा। कृपया परिरक्षितां बुद्धिप्रदमान् इं समर्पयामि। समर्पितकदलीफलन्दमहानैवेद्यं विसर्जयामि। तृप्तिरस्तु। नीराजनविनियोगः नीराजनार्थे पुष्पाक्षरां समर्पयामि। सकलाराधनैः स्वस्तिरस्तु। क्षेत्रस्यादिवतं प्रार्थयेत् क्षेत्रस्य वदनावयकं हितेन विजामसि तामश्वं बोषदित्वासरोपणातीर्षे क्षेत्रमादाय नमः। वास्तोष्पदे प्रजानि शिष्टान् स्वामीरो नमीवो भवानः चित्वे भये प्रतिन्नोजहस्व छन्न एतद्विपदे शनिष्पदे नमीवः वास्तोष्पदे विश्वान् उपान्याक्षन् सखा आसुषेव एदिनः गणपतिक्षेत्रमादवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेव देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ॐ शान्तिः शान्तिः शान्तिः। ॐ शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तये। ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतंतरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहर्षकवर्षे बौद्धावतारे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये क्रोधिनामवत्सरस्य उत्तरायणे वसन्तऋतौ वैशाखमासे शुक्लपक्षे अद्य द्वादश्यां तिथौ मानवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ ममोपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषणविधानीं मनुष्ये द्विजन्म विशेषं प्राप्तवतोः नागराजनामनिहस्य ज्येष्ठानक्षत्रे वृश्चिकराशो जातस्य सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापान स्वर्णस्तेय गुरुतर्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेद
धान्यरौप्य परुस्तेज शूद्रप्रेष्यत्व अंत्यहीनसख्य सुतत्याग दारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषण क्षेत्रहरणादि आततायित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षण निमित्तानां गार्हस्थ्य पंचमहायज्ञादि अकरण निमित्तानां महापातकानां अतिपातकानां उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां यातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानां अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमान वर्तिष्यमाण समस्तरोगपीडापरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेष्कृत क्रियमाण करिष्यमाण सकल मंत्रतंत्र यंत्रौषध विषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नव नवजनित तापत्रय निवृत्त्यर्थं गृहे वसदां द्विपदां चतुष्पदां च नीरोग्यशताजुष्यसिद्ध्यर्थं पुत्रपौत्र धनधान्य तेजो लक्ष्म्यादि सकल संपत्समृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्री बसवेश्वरस्य पूर्ण अनुग्रह प्रसारसिद्ध्यर्थम् आचार्यमुखेन अतिरुद्र महायाग महाप्रायश्चित्त मंगल शिवाराधनं कर्म करिष्ये। ओम नमो हिरण्यबाहुदेशे नान्दे दिशान्तप्रदे नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां नमस्कृतिञ्जराय तुषीपते पथीताम्रते नमो भ्रुजाव्याधिनेन्नाताम्रते नमो नमो हरिकेशायोपवीतने पुष्टाताम्रते नमो नमो नमस्य हेत्ति जगताम्रते नमो नमो रुद्राय स्वामिने क्षेत्राणाम्रते नमो नमः सूतायान्तायवनातां पतजे नमो नमो रोहिताय स्वर्दे वृक्षाणाम्रते नमो नमो इन्द्रणे पालिताय वृक्षाणाम्रते नमो नमो वन्दते आर्यवस्त्रनायोधते आम्रते नमो नमो उच्चैर्घोषाय क्रन्दजले पत्तीनाम्रते नमो नमः स्नवीताय धाते सत्त्वनां पतजे नमः नमः सहमानाय व्याधिनीनाम्रते नमो नमः कुमाय निषङ्गिणे एस्तेदाताम्रते नमो नमो निषङ्गिण विशुचिमते पुष्कराताम्रते नमो नमो विञ्चते नमो नमो निचैरवे परिचरायान्याताम्रते नमो नमः सुखाभ्यो मुष्णताम्रते नमो नमो सुभ्यो नक्षत्रभ्यस्तगन्ताताम्रते नमो नमः पुष्णीषणे कृतनारुकुञ्जाताम्रते नमो नमः ईशुमद्भ्यो धन्माविभ्यस्तवो नमो नमः आत्मीयारेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आदिच्छद्भ्यो विकृतभ्यश्च वो नमो नमोऽस्त्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च वो नमो नमः सुपद्भ्यो जाग्रभ्यश्च वो नमो नमः तिष्ठद्भ्यो धामभ्यश्च वो नमो नमः सभाभ्यस्मामृभ्यश्च वो नमो नमो अश्वेभ्यो सुवरिभ्यश्च वो नमः नमः आव्याधिनेभ्यो विच्छिन्देभ्यश्च वो नमो नमः उगणाभ्यश्च गृह्मतेभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्वरिभ्यश्च वो नमो नमः प्रातेभ्यो रासपतिभ्यश्च वो नमो नमो अग्नेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यक्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यश्चङ्ग्रहेभ्यश्च वो नमो नमः पक्षभ्यो रथकालेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः विषेभ्यो विषालेभ्यश्च वो नमो नमः ऋषभ्यो नगरभ्यश्च वो नमो नमः मृगभ्यश्च वो नमो नमः श्वभ्यश्च वो नमः नमो भुवाय च रुद्राय च नमः श्रुवाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युत्थकेशाय नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो गिरिष्टमाय च नमो अश्वत्वाय च वामनाय च नमो बृहते च वरजीतसे च नमो वृद्धाय च संवृद्धने च नमो प्रियाय च प्रथमाय च नमः आशवेजाय च नमः शीघ्रयाय च शीघ्राय च नमः ऊर्व्याय च पश्चिन्याय च नमः स्रोतस्याय च दीप्ताय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च व्रजाय च नमो मध्यमाय च अपगर्भाय च नमो गन्ध्याय च नमः स्तोभ्याय च
प्रतिसर्याय नमो जाम्याय लक्ष्येम्याय नमः उर्वर्याय कल्याय नमः श्लोक्याय नामधान्याय नमो विद्याय लक्ष्याय प्रवश्रवाय प्रतिश्रवाय नमः आशुरेणाय चाशुरथाय नमः शूराय नाभिन्द्रे नमो वर्मिणे तवरूथने नमो विद्ये च कवचने नमः श्रुताय च श्रुतसेनाय च नमो दुर्भ्याय च हनन्याय नमो दुष्टवे प्रवर्षाय नमो दूताय प्रहिताय नमो निषङ्गिणे ते श्रुते च नमस्तीक्ष्णे सुवेदाय नमः स्वायुधाय च सुदन्तने नमः शिष्याय तवध्याय नमः काट्याय दीप्याय नमः सुबुद्ध्याय सरस्याय नमो नाद्याय च वैशन्ताय नमः कोप्याय दाप्याय नमो वर्षाय नमो दीप्याय च विद्युत्याय नमः ईध्र्याय चारुप्याय नमो वात्याय च रेश्मिजाय नमो वास्तव्याय वास्तुपाय च नमः सोमाय च रुद्राय नमस्ताम्राय च अरुणाय नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च सूर्यवधाय च नमो इन्द्राय च हनीते च नमो क्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मजोभवे च नमः शङ्कराय च मजस्कराय च नमः शिवाय च शिवतराय च नमः तीक्षाय च गोल्याय च नमः पाद्याय च आर्याय च नमः प्रतरणाय च स्तोत्रणाय च नमः आचार्याय च आद्याय च नमः शिष्याय च भेन्याय च नमः शिरस्याय च प्रभाष्याय च नमः इरण्याय च प्रपथ्याय च नमः किंसराय च क्षीणाय च नमः कवर्तने च परस्तजे नमो गोष्ठाय च कृत्याय नमः संख्याय च गेष्याय नमः नाट्याय च गह्वरेष्ठाय च नमो ओकृतज्ञाय च निवेष्ठ्याय च नमः पाकुंसुभ्याय च पदस्याय च नमः शुष्ट्याय च हरित्याय च नमोदोप्याय दोप्याय च ओव्याय च सौम्याय च नमः पुण्याय च वर्णहद्याय च उपप्रवाणाय च विघ्नते च नमः आखिलते च प्रक्षिते नमोऽस्तुतेभ्यो देवानागमसदेभ्यो नमो क्षीरकेभ्यो नमो विचिन्मत्केभ्यो नमः आनिलकेभ्यो नमः आनिलकेभ्यः ॐ शान्तिः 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 ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानोपगमः प्राचीनामुखाकृति ॐ भूः साम्बसदाशिवरुद्रमावाह्यामि ॐ भवः साम्बसदाशिवरुद्रमावाह्यामि ॐ स्वः साम्बसदाशिवरुद्रमावाह्यामि आवाहित साम्बसदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादाग्नयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमध्यमपतोषवे नमः नमस्ते अस्त्रन्वने बाभ्यातदेवः यात इतो शिवदमाशिवं बभूवते नमः शिवासवद्या यातवतयानोर्तुणया याते रुद्रशिवातनोरहोरापावकाशिनी प्रजानस्प्रभासन्दवजागरिन्दाभिजागरीः यामिषुङ्गिरिशन्तहस्तेव वृषत्वे शिवाङ्गिरित्रताङ्गुर्माशिवं दयः पुरुषङ्गिरः शिवेन सदात्वागृहाच्छादांसि यथा सर्वमिद्यगतलक्ष्मं सुमनाथद अध्यवोदते वक्ता प्रथमो देव्योऽभिषग अहेकष्टसर्वान्नं सर्वाश्च यातुधान्यः असो व्यस्ताम्रो अरुणवतमब्धसुमङ्गलः ये देवागं रुद्राभितो इक्षुष्टास्तास्त्रशोभिषागं हेडीमः असो यो भर्तनीलग्रीपोविलोगितः उदयङ्गोपादशङ्करहाद्यः उदयं विश्वाभूतानितस्तोयातः नमो अस्मीर्ग्रीवाय सहस्राक्षाय अथो ये अस्यत्वारोहन्तेभ्यो नमः प्रमुञ्चधन्धनस्तोभजोदात्योज्यां याश्चदेः तैरप्राताभगवोप अवतप्यधनुष्पगं सहस्राक्षसते शुभे निशीर्यसुजानां मुखाशिवो स्मनाभवः विद्यन्धनुष्कवज्रोषध्यो बाणवागमुत अनेशन्नस्तेव आपुरस्त्रिशङ्गतेः यातेः धर्मेष्टमास्तेव भूतेनो प्रजास्मान् विश्वतत्त्वलक्ष्मणापरिभुजा नमस्ते स्वाधारानादुराजस्वे उभाभ्यादेवोपाभ्यान्तरसुन्दरे परितेरन्दरो हेतरस्नान् वर्णत्व विश्वः अथो यशुदिष्टवादे हस्तन्यलेखितं शम्भवेर्महानमस्तेस्तु भगवन्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय गन्धाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे नाम्ये ईशान्तपदे नमो नमो मुख्येभ्यो निकेशेभ्योदां पदे नमो नमस्तुञ्जनाय तुषीमते कथीरां पदे पूर्वो पुरुषाज्ञान्तेन्द्रां पदे नमो नमो हरिकेशायो विदेवतां पदे नमो नमो भवस्य हेत्रेदगतां पदे नमो नमो रुद्राजात्ताये क्षेत्राणां पदे नमो नमः सूताजाहिताजनानां पदे नमो नमो रोहिताजस्थपदेभ्यानां पदे नमो नमो गणे वाणिजानरक्षाणां पदे नमो नमो भुवन्तदेवार्यस्तनाजोषधीनां पदे नमो नमः उच्चैर्घोषाजाकन्दरतीनां पदे नमो नमः कृष्णमीताजावरेप्रां पदे नमः नमः सहमानाय व्याधीनां पदे नमो नमः कुम्भाय निषङ्गिने एस्तेनां पदे नमो नमो निषङ्गिन ईशुधिमतेरुत्राणां पदे नमो नमो
परिपञ्चदयस्ताजूनां हृदय नमो नमो निकेतदेवतराजान्यानां हृदय नमो नमस्तकादिभ्यो दिघागुंभ्यो वस्तुतां हृदय नमो नमो नमः नक्तञ्जरभ्यो प्रगन्तानां हृदय नमो नमो श्रीषणेकजनारूञ्चानां हृदय नमो नमः ईशवभ्यो धन्वाभ्यश्च नमो नमो आदन्वानेभ्यः प्रतिदधानेभ्यश्च ओ नमो नमः आयच्छद्भ्यो विदधद्भ्यश्च ओ नमो नमो अस्यद्भ्यो विद्यद्भ्यश्च ओ नमो नमः आसीनेभ्यश्च ओ नमो नमः सुपद्भ्यो जाग्रद्भ्यश्च ओ नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च ओ नमो नमः सभाभ्यस्तमाभ्यश्च ओ नमो नमो अष्टेभ्यो अष्टपदिभ्यश्च ओ नमः नमो भवाय च रुद्राय च नमः ॐ नमः आद्यात्मेभ्यो हिन्देभ्यश्च ओ नमो नमः गुणाभ्यश्च कुमदेभ्यश्च ओ नमो नमः क्षयभ्यो क्षपदिभ्यश्च ओ नमो नमः गुणातेभ्यो प्रातपतिभ्यश्च ओ नमो नमः गणेभ्यो गणपतिभ्यश्च ओ नमो नमो विरूपेभ्यो स्वरूपेभ्यश्च ओ नमो नमः महद्भ्याक्षुलिकेभ्यश्च ओ नमो नमो अर्थेभ्यो अर्थेभ्यश्च ओ नमो नमो अर्थेभ्यो रथपतिभ्यश्च ओ नमो नमः सेनाभ्यश्च ओ नमो नमः क्षत्रिभ्यः सङ्ग्रहेभ्यश्च ओ नमो नमस्तक्षभ्यो अर्घारेभ्यश्च ओ नमो नमः पुराणेभ्यः कर्मारेभ्यश्च ओ नमो नमः पुञ्जिष्टेभ्यो अर्घारेभ्यश्च ओ नमो नमः ईशतुभ्यो मगद्भ्यश्च ओ नमो नमः मृगजुभ्यश्च ओ नमो नमः श्वभ्यश्च ओ नमः नमो भवाय च रुद्राय नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्जने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो केशाय च शिबिविष्टाय च नमो मीषुत्तमाय च नमो अक्षस्ताय च नवाग्नाय च नमो घटे च वर्षीय च नमो वृद्धाय च संवृद्धने च नमो प्रियाय च प्रथमाय च नमः आशवेताय च नमः शीघ्राय च शीभ्याय च नमः ऊर्ध्याय च वस्तुन्याय च नमः स्तोत्र्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च मध्वाय च नमो जगन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च सावधान्याय च नमो विन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुरेणाय च आशुरथाय च नमः शूराय च अवभिन्दते च नमो ब्रह्मिणे च वरूथिने च नमो ब्रह्मिणे च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो दृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो ब्रह्मिणे च श्रुतपते च नमस्तीक्ष्णे च वेदाय गणे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैदन्ताय च नमः कूप्याय च डाट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः एध्वजाय च डार्प्याय च नमो वात्याय च रेष्मिडाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च भगवतये च नमो उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हिन्द्रे च हनीयसे च नमो क्षयभ्यो ऋकेभ्यो नमस्तानाय च नमः शम्भवे च भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च गोण्याय च नमः पार्याय च पार्याय च नमः प्रणाय च उत्तरणाय च नमः आताभ्याय च आद्याय च नमः शिष्याय च धेन्याय च नमः शिखत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवथ्याय च नमः शिरुञ्जनाय च क्षेणाय च नमः कवचने च तत्पदे च नमो गोष्ठ्याय च गह्याय च नमः स्तभ्याय च गेह्याय च नमः काट्याय च जक्परेष्ठाय च नमो अप्रविद्याय च निवेष्ठाय च नमः पाकुन्दभ्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च गौरप्याय च नमो ऊर्जाय च सोऽज्ञाय च नमः प्रज्ञाय च वह्नत्याय च नमो प्रवाणाय च विघ्नते च नमः आखिलते रत्प्रक्षिलते नमो केकेभ्यो देवानामृतेभ्यो नमो खेणकेभ्यो नमो विष्णुकेभ्यो नमः आनिलतेभ्यो नमः आनीलकेभ्यः द्राके अन्धदत्पते दरिद्रं नीललोहिता येषां पुरुषाणाम् येषां पुरूणां बाधेर्मारोपो येषां किञ्चनावद याते शिवानो शिवाविश्वाः वेदति शिवारुद्रस्य भेदति पितामृतयुधे इमागुं रुद्राय रसयत्रे क्षणीराय प्रभराभे पतिं यथा नश्यमसत्प्रदेशुं स्तङ्नावे स्नातुं मृणानो रुद्रो नमोमेश्वरक्षेत्रीराय वसादेवते गच्छन्तोष्टमनुराजेतान्तदस्यावतरद्रपणितौ मानो महान्तपदमानोऽभ्यकं मानोखण्डपदमानोक्षणं मानोपधेक्तरं मोदवातं मयामानस्तनवोर्तरदेशः मानस्तोकेतनये मा आयुषमानोघोषमानश्चेषुदेशः वीरान् मानो रुद्रभागोदेशत्तन्तोर्मदाधेतवे आरात्ते गोभ्यन्तपुरुषघ्ने क्षरद्वीराय सुन्वस्मैते अस्तु रक्षादनो अधिदेव प्रोह्यदादनस्तन्मच्छद्वः सुहिष्टुदङ्गर्तसंजवान् मृगन्नभीवमोहं वास्तुमग्रं विनायकत्रेर्दस्वानो नीचस्नेवन्दुसेनाः परिणोरुत्रस्य हेतर्नक्वरिते सत्तुर्मृगधायोः अवस्थिरामगवद्वस्त्रस्वमेतस्तोकाय तनजाय वृदया नीरुष्टमशिपदमशिवोरस्मना भव परमे वृक्षायुन्निधारिकृत्यमुदान आतर्पिनाकं बिभ्रदागहि विकिरिदविलोहितनमस्तेऽस्तु भगवः यास्ते सहस्रगुं हेतजोद्यमस्तन्यवन्तुताः सहस्राणि सहस्रदा वाकुपोऽस्तु हेतजः तासामीशानो भगवः प्राचीनामुखाकृति
सहस्राणि सहस्रशोरे रुद्राभूम्यां तेषां सहस्रजोजने प्रधन्वारिमसि नमोर्द्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं मातो वृषविषवस्तेभ्यो दशप्रा चेत् दशदक्षिणा दशप्रतीचीर्दशोदीचीर्वास्तेभ्यो नमस्तेनो प्रलयन्तु तेजं विष्णो यस्तनोद्वेष्टितं भोजम्भे दधामि हर नमः पार्वतीपदये हर हर महादेव ॐ मृत्युन्दश्चत्वायुर्वर्धताम् ॐ शान्तिः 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 त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनमुर्वारुकमबन्धान् मृत्योर्मुक्षीपामदार यो रुद्रोग्रं यो ओषधीर्यो रुद्रोष्वा भुवनावेशस्मै रुद्राणमोऽस्तु नमोऽस्तु हि यस्वशुसुधन्वायो विश्वस्य क्षेत्रवेदस्य क्ष्वा आमहे सोमरथा युद्धन्वस्य अयं मे स्तोभवानयं मे पुत्रः अयं मे विश्वे एष्टोजिमुषवाविवृषः ये ते सहस्रमयुतं पाशा मृत्योवर्त्यायन्तवे तान् यज्ञस्य वानिनासरपानवेदामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राजस्तमे मृत्युर्मे पाहि प्राणानां ग्रन्थिरस्य रुद्रो मा व्यान्तकः तेनान्नेनाप्यायस्व सदाशिवोम् ॐ शान्तिः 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 ॐ नवशक्तिपूजां करिष्ये ॐ वावायीर्वः ज्येष्ठायीर्वः रौद्रीर्वः काल्यीर्वः कलविकलन्नीर्वः बलविकलन्नीर्वः बलप्रमथिन्नीर्वः मनोन्बन्धीर्वः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवचं शुद्धं त्वामद्य परमेश्वर अरण्याभिवाह्यासम्मूर्त्याम् आवाहयाम्यहम् ॐ भूद्भुवस्वरों सशक्तिसाङ्गसायुधसवाहर सपरिवार सर्वालङ्कारभूषित साम्बसदाशिवरुद्रार्भ ॐ भूर्भुवस्वरों आवाहयामि आवाहितो भव समस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवगुण्ठितो भव अप्रतीक्नो भव व्याप्तो भव स्पन्दनपदो भव क्षमस्वात् अन्निध्यं कुरु ॐ तत्पुरुषायुग्मे वः देवादिभिः तन्नोरुद्रः प्रचोदयात् वामदेव ऋषिः पुङ्क्तिष्णः तथा शिवरुद्रो देवता बिभ्रद्दोर्भिः कुठारं मृगमभजवनो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसिजनिलयो व्याघ्रधर्मात्तमासाः ध्येयो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः यक्षकोटीरकोटीघटितदुहिनरोच्चिष्टलोत्तुङ्गमौलिः ॐ नमः शिवाय लं पृथिव्यात्मनेर्वा गन्धं नृप्यामि आकाशात्मनेर्वा पुष्पं नृप्यामि वायुवात्मनेर्वा धूपं नृप्यामि क्षमपदात्मनेर्वा नैवेद्यं नृप्यामि संसोमात्मनेर्वा ताम्बूलं समर्पयामि गन्धादिपञ्चोपचारेण पूज्य सकलाराधनैश्वर्चितमस्तु द्वादशनामपूजां करिष्ये ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय मे नमो नमः भवे भवेनादिभवे भवस्व मां भवोद्भवाय नमः समृद्धदाय रुद्रामश्रीन्महागणाधीश्वराय नमः वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि साध्यन्द्रवत्सयुक्तं वन्दिना ज्योतिर्मया दीपं ग्रहाणदेवेश त्रैलोक्यविलापः दीपं दर्शयामि निवेद्यार्थे ॐ विश्वामित्र ऋषिः गायत्री छन्दस्सविदा देवता तत्सवितृवरेण्यं भर्गो देवस्य नेमिः धियो जो नः प्रचोदयात् अमृती भव सत्यं दुष्टेन परिषिञ्चामि साम्बसदाशिवरुद्रान्मः महागणाधीश्वरान्मः निवेद्यार्थेदं नालिकेर्गण्डं च कदलीफलं च आजकुडं च महानिवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोस्मदे स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया वेक्षणां समर्पित
नारिकेलकण्डं च कदलीफलं च आजकुटं च महानैवेद्यम् विसर्जयामि तृप्तिरस्तु। अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने विनियोगः। ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः प्राचीनामखाकृति गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठदानं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिविश्वेन सादरं श्रीविघ्नेश्वराय नमः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। ॐ राजाधिराजाय प्रसह्य साहिने नमो भजं वै श्रवणाय कुर्महे समे कामाङ्कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। पर्याप्त्या अनन्तराजाय सर्वस्तोमोतिरात्र उत्तममहद्भवति सर्वस्याप्ति सर्वस्य सिद्धि सर्वमेव तेनाप्नोति सर्वं जयति यो वेदादुस्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतिरेनस्य यः परः स महेश्वरः। सपरिवारसहित श्री साधुनाथपुत्रे नमः। श्रीमन्महागणाधीष्ठानः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि धर्माणि कृतानि च तानि तानि विनश्यन्ति लक्ष्यपदेवरे पापोऽहं पापकर्मात्मं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल प्रदक्षिणनमस्कारादि सर्वोपचारपूजाः समर्पयामि। पश्चात् प्रसन्नपूजां करिष्ये। ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासदे नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि। प्रसन्नार्घ्यं समर्पयामि। ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भानचन्द्राय नमः गजाननाय नमः महागणपतये नमः। प्रसन्नपूजां समर्पयामि। प्रसन्नार्घ्यं समर्पयामि। ॐ यस्य स्तत्यादरामोक्त्या पूजा यज्ञक्रियादिषु न्यूनं सम्पूर्णराञ्यादि सद्यो वन्देदमच्युतम्। इतः पूर्वं प्राणबुद्धिदेह धर्माधिकारतः जाग्रत्स्वप्नवृत्तवस्थासु मनसा वाचा कर्मणा स्ताभ्यां मध्यावतरेण शिष्टा
यत्कृतं यत्कृतं यद्धत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवाय समर्पयामि अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरप्रियतां तत्सद्ब्रह्मार्पणमस्तु। ॐ इडादे बहूर्मनुर्यज्ञनेर्बृहस्पतिरुक्थामदानिषगं सषद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मामाहिगुं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुपदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ।